ನಾರಾಯಣ ಅಖಿಲ ಗುರೋ ಭಗವನ್ ನಮಸ್ತೆ. ನಮಸ್ತೆ. ದಶಕಂ 16 ನರನಾರಾಯಣಯೋಃ ಅವತಾರಃ ದಕ್ಷಯಾಗಃ ಚ. ದಕ್ಷೋ ವಿರಿಂಚತನಯೋಥ मनोस्तनूजां दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिहशो लब्ध्वा प्रसूतिमिह शोषो दशशापकन्याः दशशापकन्याः लब्ध्वा प्रसूतिमिहशो लब्ध्वा प्रसूतिमिह शो दशचापकन्याः दशचापकन्याः धर्मे त्रयोदश ददौ धर्मे त्रयोदश दतौ पितृषु स्वधाञ्च पितृषु स्वदां च धर्मे त्रयोदश ददौ धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च पितृषु स्वदां च स्वाहां हविर्भुजि सतीं स्वाहामविर्भुजि सतीं गिरिशे त्वदंशे गिरिशे त्वदंशे स्वाहां हविर्भुजि सतीं स्वाहामविर्भुजि सतीं गिरिशे त्वदंशे गिरिशे त्वदंशे दक्षो विरिञ्चतनयोऽथ मनुस्तनूजाम् दक्षो विरिञ्चतनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्याः लब्ध्वा प्रसूतिमिह षोडशचापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च धर्मे त्रयोदश ददौ पितृषु स्वदां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे स्वाहामविर्भुजि सतीं गिरिशे त्वदंशे दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् शुशुवे भवन्तं मूर्तिर्हि धर्मगृहिणी मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् शुशुवे भवन्तं नारायणं नरसखम् नारायणं नरसकं महितानुभावम् महितानुभावं नारायणं नरसखम् नारायणं नरसकं महितानुभावम् महितानुभावं यज्जन्मनि प्रमुदिताः यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः कृततूर्यघोषाः यज्जन्मनि प्रमुदिताः यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः कृततूर्यघोषाः पुष्पोत्करान् प्रववृशुर् पुष्पोत्करान् प्रवुरुषुर् नुनुवो सुरौघाः नुनुवोर्सुरौगाः पुष्पोत्करान् प्रववृशुर् पुष्पोत्करान् प्रवुषुर् नुनुवो सुरौघाः
नुनुवोर्सुरौगाः मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम् नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः यज्जन्मनि प्रमुदिताः ऋततूर्यकोशाः पुष्पोत्करान् प्रववृशोर्नुनुवोः सुरौघाः पुष्पोत्करान् प्रवुरुषुर्नुनुवुर्सुरौगाः मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृशोर्नुनुवोः सुरौघाः दैत्यं सहस्रकवचम् दैत्यं सहस्रकवचम् कवचैः परीतम् कवचैः भरितम् दैत्यं सहस्रकवचम् दैत्यै सहस्रकवचम् कवचैः परीतम् कवचैः परीतम् साहस्रवत्सरतपस् साहस्रवत्सरतपस् समराभिलव्यैः समराभिलव्यैः साहस्रवत्सरतपस् साहस्रवत्सरतपस् समराभिलव्यैः समराभिलव्यैः पर्यायनिर्मिततपस् पर्यायनिर्मिततपस् समरौ भवन्तौ समरौ भवन्तौ पर्यायनिर्मिततपस् पर्यायनिर्मिततपस् समरौ भवन्तौ समरौ भवन्तौ शिष्टैककङ्कटममुम् शिष्टैककङ्कटममुम् न्यहतां सलीलम् न्यहतां सलीलम् शिष्टैककङ्कटममुम् शिष्टैककङ्कटममुम् न्यहतां सलीलम् न्यहतां सलीलम् दैत्यं सहस्रकवचं कवचैः परीतम् दैत्यं सहस्रकवचं कवचैर्परीतम् साहस्रवत्सरतपः समराभिलव्यैः साहस्रवत्सरतपस्तमराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ पर्यायनिर्मिततपस्तमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् शिष्टैककङ्कटममुं न्यहतां सलीलम् दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन् उपदिशन् अन्वाचरन् उपदिशन् अपि मोक्षधर्मम् नपि मोक्षधर्मम् अन्वाचरन् उपदिशन् अन्वाचरन् उपदिशन् अपि मोक्षधर्मम् अपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिका त्वं भ्रातृमान् बदरिका श्रममध्यवात्सीः
श्रममद्यवात्सीः त्वं भ्रातृमान् बदरिका त्वं भ्रातृमान् बदरिका श्रममध्यवात्सीः श्रममद्यवात्सीः शक्रोऽथ ते शमतपो क्रोधते समतपो बलनिस्सहात्मा बलनिस्सहात्मा शक्रोऽथ ते शमतपो क्रोधते समतपो बलनिस्सहात्मा बलनिस्सहात्मा दिव्याङ्गना परिवृतम् दिव्याङ्गना परिवृतम् प्रजिघायमारम् प्रजिकायमारम् दिव्याङ्गना परिवृतम् दिव्याङ्गना परिवृतम् प्रजिघायमारम् प्रजिकायमारम् अन्वाचरन् उपदिशन् अपि मोक्षधर्मम् अन्वाचरन् उपदिशन् अपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः त्वं भ्रातृमान् बदरिका श्रममद्यवात्सीः शक्रोऽथ ते शमतपो बलनिस्सहात्मा शक्रोधते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतम् प्रजिघायमारम् दिव्याङ्गना परिवृतम् प्रजिगायमारम् अन्वाचरन् उपदिशन् अपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतम् प्रजिघायमारम् कामो वसन्तमलया कामो वसन्तमलया नीलबन्धुशाली नीलबन्धुशाली कामो वसन्तमलया कामो वसन्तमलया नीलबन्धुशाली नीलबन्धुशाली कान्ताकटाक्षविशिखैर् विकसद्विलासैः विकसद्विलासैः कान्ताकटाक्षविशिखैर् विकसद्विलासैः विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्प विद्यन्मुहुर्मुहुरकम्प मुदीक्ष्य च त्वाम् उदीक्ष्य च त्वाम् विद्यन्मुहुर्मुहुरकम्प विद्यन्मुहुर्मुहुरकम्प मुदीक्ष्य च त्वाम् मुदीक्ष्य च त्वाम् भीतस्त्वयाथ जगदे भीतस्त्वयात जगते मृदुहासभाजा मृदुहासभाजा भीतस्त्वयाथ जगते भीतस्त्वयाद जगते मृदुहासभाजा मृदुहासभाजा कामो वसन्तमलया नीलबन्धुशाली कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः कान्ताकटाक्षविसिगैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्त्वयाथ जगदे
मृदुहासभाजा भीतस्त्वया जगते मृदुहासभाजा कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्त भीत्यालमङ्गज वसन्त सुराङ्गनावो सुराङ्गनावो भीत्यालमङ्गजवसन्त भीत्यालमङ्गज वसन्त सुराङ्गनावो सुराङ्गनावो मन्मानसन्त्विह जुषुद् मन्मानसं त्विहजुषोत् त्वमिति ब्रुवाणः त्वमिति ब्रुवाणः मन्मानसन्त्विह जुषद् मन्मानसं त्विहजुषत् त्वमिति ब्रुवाणः त्वमिति ब्रुवाणः त्वं विस्मयेन परितस् त्वं विस्मयेन परितस् स्तुवतामथैषाम् स्तुवतामदैक्षाम् त्वं विस्मयेन परितस् त्वं विस्मयेन परितस् स्तुवतामथैषाम् स्तुवतामदैषाम् प्रादर्शयस्व परिचा प्रादर्शय स्वपरिचा रककातराक्षीः रगकादराक्षीः प्रादर्शयस्व परिचा प्रादर्शय स्वपरिचा रककातराक्षीः रगकादराक्षीः भीत्यालमङ्गजवसन्तसुराङ्गनावो भीत्यालमङ्गज वसन्त सुराङ्गनावो मन्मानसन्त्विह जुषद्वमिति ब्रुवाणः मन्मानसं त्विहजुषत् त्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषाम् त्वं विस्मयेन परितस्तुवत्तामदैक्षाम् प्रादर्शयस्व परिचारककातराक्षीः प्रादर्शय स्वपरिचारककादराक्षीः भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसन्त्विह जुषद्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामथैषाम् प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता सम्मोहनाय मिलिता मदनादयस्ते मदनादयस्ते सम्मोहनाय मिलिता सम्मोहनाय मिलिता मदनादयस्ते मदनादयस्ते त्वद्दासिका परिमळै त्वद्दासिका परिमलै किल मोहमापुः किल मोहमापुः त्वद्दासिका परिमळै त्वद्दासिका परिमलै किल मोहमापुः किल मोहमापुः दत्तां त्वया च जुगृहोस् दत्तां त्वया च जुगृहुः त्रपयैव सर्व त्रपयैव सर्व दत्तां त्वया च जुगृहोस्
दत्तां त्वया च जुगृहुः त्रपयैव सर्व त्रपयैव सर्व स्वर्वासि गर्वशमनीम् स्वर्वासि गर्वसमनीं पुनरोर्वशीं ताम् पुनरोर्वशीं ताम् स्वर्वासि गर्वशमनीम् स्वर्वासि गर्वसमनीं पुनरोर्वशीं ताम् पुनरोर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमळैः किल मोहमापुः त्वद्दासिका परिमळैः किल मोहमापुः दत्तां त्वया च जुगृहोस्त्रपयैव सर्व दत्तां त्वया च जुगृहुर्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरोर्वशीं ताम् सर्वासि गर्वसमनीं पुनरोर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमळैः किल मोहमापुः दत्तां त्वया च जगृहोस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरोर्वशीं ताम् दृष्ट्वोर्वशीं तव कथां च दृष्ट्वोर्वशीं तव कदां च निशम्य शक्रः निशम्य शक्रः दृष्ट्वोर्वशीं तव कथां च दृष्ट्वोर्वशीं तव कदां च निशम्य शक्रः निशम्य शक्रः पर्याकुलो जनिभवन् पर्याकुलो जनिभवन् महिमावमर्शात् महिमावमर्शात् पर्याकुलो जनिभवन् पर्याकुलो जनिभवन् महिमावमर्शात् महिमावमर्शात् एवं प्रशान्तरमणीय एवं प्रशान्तरमणीय तरावतारात् तरावतारात् एवं प्रशान्तरमणीय एवं प्रशान्तरमणीय तरावतारात् तरावतारात् त्वत्तोऽधिको वरद कृष्ण त्वत्तोऽधिको वरद कृष्ण तनोस्त्वमेव धनुस्त्वमेव त्वत्तोऽधिको वरद कृष्ण त्वत्तोऽधिको वरद कृष्ण तनोस्त्वमेव धनुस्त्वमेव दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः दृष्ट्वो वशीं तव कदां च निशम्य चक्रः पर्याकुलो जनिभवन् महिमावमर्शात् पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् एवं प्रशान्तरमणीय तरावतारात् त्वत्तोऽधिको वरद कृष्णतनोस्त्वमेव त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात्
त्वत्तोऽधिको वरद कृष्णतनोस्त्वमेव दक्षस्तु धातुरतिलाल दक्षस्तु धातु अधिलाल नयारजोन्धो नयारजोन्तो दक्षस्तु धातुरतिलाल दक्षस्तु धातु अधिलाल नयारजोन्धो नयारजोन्तो नात्यादृतस्त्वयि च कष्ट नात्यादृतस्त्वयि च कष्ट मशान्तिरासीत् मशान्तिरासीत् नात्यादृतस्त्वयि च कष्ट नात्यादृतस्त्वयि च कष्ट मशान्तिरासीत् मशान्तिरासीत् येन व्यरुन्धसभवत् येन व्यरुन्धसभवत् तनुमेव शर्वम् तनुमेव सर्वम् येन व्यरुन्धसभवत् येन व्यरुन्धसभवत् तनुमेव शर्वम् तनुमेव सर्वम् यज्ञे च वैरपिशुने यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् स्वसुतां व्यमानीत् यज्ञे च वैरपिशुने यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनयारजोन्धो दक्षस्तु तादु अधिलाल नयारजोन्तो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् नात्यादृतस्त्वयि च कष्टमशान्तरासीत् येन व्यरुन्धसभवत्तनुमेव सर्वम् येन व्यरुन्धसभवत् तनुमेव सर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् दक्षस्तु धातुरतिलालनयारजोन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धसभवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमखस् क्रुद्धेशमर्दितमगस् स तु कृत्तशीर्षो स तु कृत्तशीर्षो क्रुद्धेशमर्दितमखस् कृत्तेशमर्दितमगस् स तु कृत्तशीर्षो स तु कृत्तशीर्षो देवप्रसादितहरा देवप्रसादितहरा दथलब्धजीवः दतलप्तजीवः देवप्रसादितहरा देवप्रसादितहरा दथलब्धजीवः दतलप्तजीवः त्वात्पूरितक्रतुवरः त्वात्पूरितक्रतुवरः पुनरापशान्तिम् पुनरापशान्तिम् त्वात्पूरितक्रतुवरः त्वात्पूरितक्रतुवरः पुनरापशान्तिम् पुनरापशान्तिम् सत्वं प्रशान्तिकरपाहि सत्वं प्रशान्तिकरपाहि मरुत्पुरेश मरुत्पुरेश सत्वं प्रशान्तिकरपाहि सत्वं प्रशान्तिकरपाहि
मरुत्पुरेश मरुत्पुरेश क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षो कृत्तेशमर्दितमकः सदुकृत्तशीर्षो देवप्रसादितहरादथ लब्धजीवः देवप्रसादितहरादतलप्तजीवः त्वात्पूरितक्रतुवरः पुनरापशान्तिम् त्वत्पूरितक्रतुवरा पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश सत्वं प्रशान्तिकर पाहि मरुत्पुरेश क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षो देवप्रसादितहरादथ लब्धजीवः त्वात्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा चरणं नारायण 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 नारायण